गोविंद जानाति, गीता जानाति. Continue. स्वाति जानाति, गौरी जानाति, मंजू जानाति, जुहू जानाति, रवि जानाति, रघु जानाति. गोविंदम पृच्छ. Continue. गीताम पृच्छ, स्वातिम पृच्छ, गौरीम पृच्छ, मंजुम पृच्छ, जुहुम पृच्छ, रविम पृच्छ, रघुम पृच्छ. साधु. गोविंद प्लस इन गोविंदेन, गीता प्लस या गीतया, एज कृपा प्लस या कृपया. Now you see, या minus य आ, यई minus य ऐ, या minus य आ, या minus य आ, याम minus य आम. Is it clear? Yes. Now, ना, रवि plus ना, रवीणा. न changes to न if it is preceded by र. Similarly, रघु plus ना, रघुणा. रवि plus a, रविये, रव्ये, make the half letter full, रवये. रघु plus a, रघ्वे, make the half letter full, रघवे. रवे, रघो, रवे, रघो, रवौ, रघौ. Now, continue. गोविंदेन किं कृतं? गीतया किं कृतं, स्वात्या किं कृतं, गौर्या किं कृतं, मंज्वा किं कृतं, जुह्वा किं कृतं. गोविंदाय देहि, गीतायै देहि, स्वात्यै देहि, गौर्यै देहि, मंज्वै देहि, जुह्वै देहि. गोविंदात् परं वद, गीतायाः परं वद, स्वात्याः परं वद, गौर्याः परं वद, मंज्वाः परं वद, जुह्वाः परं वद. गोविन्दस्य धाम किं? गीतायाः धाम किं? स्वात्याः धाम किं? गौर्याः धाम किं? मंज्वाः धाम किं? जुह्वाः धाम किं? गोविंदे विश्वासं कुरु, गीतायां विश्वासं कुरु, स्वात्यां विश्वासं कुरु, गौर्यां विश्वासं कुरु, मंज्वां विश्वासं कुरु, जुह्वां विश्वासं कुरु. साधु. रविणा किं कृतं, रघुणा किं कृतं, रवये देहि, रघवे देहि, रवे परं वद, रघो परं वद, रवे धाम किं, रघो धाम किं, रवौ विश्वासं कुरु, रघौ विश्वासं कुरु. एष आदेश ह्यविधिपूर्वकम्, एष आदेश ह्यविधिपूर्वकम्, अद्यश एष आदेश ह्यविधिपूर्वकम्, एष आदेश ह्यविधिपूर्वकम्. युवं थत्ततोंसिस् तस्तं तौ थस्तं युवं, युवं थत्ततोंसिस् तस्तं तौ थस्तं युवं, युवं
स तिन्तु न्यूस्ते अद्य यूयं पठथ श्वः यूयं पठिष्यथ एष आदेश यूयं पठत ह्यः यूयम् अपठत विधिपूर्वकं यूयं पठेत। अद्य त्वं पठसि श्वः त्वं पठिष्यसि एष आदेशः त्वं पठ ह्यः त्वम् अपठ विधिपूर्वकं त्वं पठेः। अद्य तौ पठतः श्वः तौ पठिष्यतः एष आदेशः तौ पठतां ह्यः तौ अपठतां विधिपूर्वकं तौ पठेताम्। अद्य युवां पठथः श्वः युवां पठिष्यथः एष आदेशो युवां पठतं ह्यः युवां अपठतं विधिपूर्वकं युवां पठेतम्। कंटिन्यू। अद्य सः पठति श्वः सः पठिष्यति एष आदेशः सः पठतु ह्यः सः अपठत् विधिपूर्वकं सः पठेत्। अद्य ते पठन्ति श्वः ते पठिष्यन्ति एष आदेशः ते पठन्तु ह्यः ते अपठन् विधिपूर्वकं ते पठेयुः। One can sing this. अद्य श्वः आर्य ह्यः विधिपूर्वकम् अद्य श्वः आर्य ह्यः विधिपूर्वकम् आमि आनि आम्यम् आबसाब आब एव आमि आनि आम्यम् आमसाम आम एम आमि आनि आम्यम् आबसाब आब एव आमि आनि आम्यम् आमसाम आम एम। Can you make sentences? Yes. Do. अद्य अहं पठामि श्वः श्वः अहं पठिष्यामि आर्य अहं पठामि ह्यः अहम् अपठं विधिपूर्वकम् अहं पठेयम्। अद्य आवां पठावः श्वः आवां पठिष्यावः आर्य आवां पठावः ह्यः आवाम् अपठाव विधिपूर्वकम् आवां पठेव। अद्य वयं पठामः श्वः वयं पठिष्यामः आर्य वयं पठामः ह्यः वयम् अपठामः विधिपूर्वकं वयं पठेम। Sadhu. Already A is here, hence this A won't work. Can you do the rest on your own? Yes. अद्य स पठति तेन किं तेपि पठन्ति अहमपि पठामि वयं सर्वेपि पठामः त्वं पठितुम् इच्छसि त्वं पठिष्यसि त्वं पठ पठित्वा आनन्दं प्राप्स्यसि। Can you do the rest on your own? This is your homework. ह्यः सः अपठत् तेन किं तेपि अपठन् अहमपि अपठं वयं सर्वेपि अपठाम ह्यस्त्वम् अपठ। Can you do the rest on your own? Yes. This is your homework. Fill in the blanks. This is your homework. फल प्लस इन फलेन बारी प्लस ना बारिणा मधु प्लस ना मधुना गोविंदेन किं कृतं हरि गोविंदेन सह आगच्छतु। Now do the rest. गीतया किं कृतं हरिः गीतया सह आगच्छतु। स्वात्या किं कृतं हरिः स्वात्या सह आगच्छतु। गौर्या किं कृतं हरिः गौर्या सह आगच्छतु। मञ्ज्वा किं कृतं हरिः मञ्ज्वा सह आगच्छतु। जुह्वा किं कृतं हरिः जुह्वा सह आगच्छतु। अभिजिता किं कृतं हरिः अभिजिता सह आगच्छतु।
विद्युता किं कृतं हरि विद्युता सह आगच्छतु रविना किं कृतं हरि रविना सह आगच्छतु रघुना किं कृतं हरि रघुना सह आगच्छतु। फल प्लस आय फलाय, बारी प्लस ने बारिणे, मधु प्लस ने मधुने, गोविंदाय रोचते हरिः गोविंदाय ददाति गोविंदाय नमः। नाउ यू डू द रेस्ट। गीतायै रोचते हरि गीतायै ददाति गीतायै नमः। स्वात्यै रोचते हरि स्वात्यै ददाति स्वात्यै नमः। गौर्यै रोचते हरि गौर्यै ददाति गौर्यै नमः। मञ्ज्यै रोचते हरि मञ्ज्यै ददाति मञ्ज्यै नमः। जुह्वै रोचते हरि जुह्वै ददाति जुह्वै नमः। अभिजीते रोचते हरि अभिजीते ददाति अभिजीते नमः। विद्युते रोचते हरि विद्युते ददाति विद्युते नमः। रवये रोचते हरि रवये ददाति रवये नमः। रघवे रोचते हरि रघवे ददाति रघवे नमः। फल प्लस आत फलात, बारी प्लस न बारिणः, मधु प्लस न मधुनः। हरिः गोविंदात् गृह्णाति हरिः गोविंदात् परम आगच्छतु। नाउ यू डू द रेस्ट। हरि गीताया गृह्णाति हरि गीताया परम आगच्छतु। हरि स्वात्या गृह्णाति हरि स्वात्या परम आगच्छतु। हरि गौर्या गृह्णाति हरि गौर्या परम आगच्छतु। हरि मञ्ज्वा गृह्णाति हरि मञ्ज्वा परम आगच्छतु। हरि जुह्वा गृह्णाति हरि जुह्वा परम आगच्छतु। हरि अभिजीता गृह्णाति हरि अभिजीता परम आगच्छतु। हरि विद्युता गृह्णाति हरि विद्युता परम आगच्छतु। हरि रवे गृह्णाति हरि रवे परम आगच्छतु। हरि रघो गृह्णाति हरि रघो परम आगच्छतु। आत्याह न गृह्णाति हरि आत्या न एतु परम, एतु इत्यस्य अर्थ आगच्छतु। फल प्लस्य फलस्य, बारी प्लस न बारिणः, मधु प्लस न मधुनः। गोविंदस्य गृहं कुत्र इदं गोविंदस्य स्थानम्। नाउ यू डू द रेस्ट। गीताया गृहं कुत्र इदं गीताया स्थानम्। स्वात्या गृहं कुत्र इदं स्वात्या स्थानम्। गौर्या गृहं कुत्र इदं गौर्या स्थानम्। मञ्ज्वा गृहं कुत्र इदं मञ्ज्वा स्थानम्। जुह्वा गृहं कुत्र इदं जुह्वा स्थानम्। अभिजिता गृहं कुत्र इदं अभिजिता स्थानम्। विद्युता गृहं कुत्र इदं विद्युता स्थानम्। रवे गृहं कुत्र इदं रवे स्थानम्। रघो गृहं कुत्र इदं रघो स्थानम्। साधु, we can sing this. स्योयः न कुत्र गृहं स्योयः न स्थानमिदं। फल प्लस ई फले, बारी प्लस नी बारिणी, मधु प्लस नी मधुनि। गोविंदे अग्निः ज्वलति हरिः गोविंदे विश्वासं करोति। नाउ यू डू द रेस्ट। गीतायाम् अग्निः ज्वलति हरि गीतायां विश्वासं करोति। स्वात्याम् अग्निः ज्वलति हरि स्वात्यां विश्वासं करोति। गौर्याम् अग्निः ज्वलति हरि गौर्यां
विश्वासं करोति। मञ्ज्वाम् अग्निः ज्वलति, हरिः मञ्ज्वां विश्वासं करोति। जिह्वाम् अग्निः ज्वलति, हरिः जिह्वां विश्वासं करोति। अभिजिति अग्निः ज्वलति, हरिः अभिजिति विश्वासं करोति। विद्युति अग्निः ज्वलति, हरिः विद्युति विश्वासं करोति। रवौ अग्निः ज्वलति, हरिः रवौ विश्वासं करोति। रघौ अग्निः ज्वलति, हरिः रघौ विश्वासं करोति। साधु। ईयाम्नि ज्वलति अग्निः, ईयाम्नि विश्वसिति, ईयाम्नि ज्वलति अग्निः, ईयाम्नि विश्वसिति। गोविंदाय रोचते, हरिः गोविंदाय ददाति, हरिः गोविंदात् गृह्णाति, हरिः गोविंदात् परम् आगच्छतु। गोविंदस्य गृहं कुत्र, इदं गोविंदस्य स्थानं। गोविंदेन किं कृतं, हरिः गोविंदेन सह आगच्छतु। हरिः गोविंदे विश्वासं करोति, गोविंदे अग्निः ज्वलति। The rest is for your homework. Can you do it? Yes. अहं त्वाम् आह्वयामि, अहं त्वया सह आलपामि, अहं तुभ्यं मिष्टान्नं ददामि, अहं त्वत् मिष्टान्नं प्राप्नोमि, अहं तव गृहं जानामि, अहं त्वयि विश्वासं करोमि, त्वं माम् आह्वयसि। कंटिन्यू। त्वं मया सह आलपसि, त्वं मह्यं मिष्टान्नं ददासि, त्वं मत् मिष्टान्नं प्राप्नोषि, त्वं मम गृहं जानासि, त्वं मयि विश्वासं करोषि। सः तां गायिकाम् आह्वयति, सः तया गायिकया सह आलपति, सः तस्याः गायिकायाः मिष्टान्नं प्राप्नोति, सः तस्याः गायिकायाः गृहं जानाति, सः तस्यां गायिकायां विश्वासं करोति। सा तं गायकं जानाति। कंटिन्यू। सा तेन गायकेन सह आलपति, सा तस्मै गायकाय मिष्टान्नं ददाति, सा तस्मात् गायकात् मिष्टान्नं प्राप्नोति, सा तस्य गायकस्य गृहं जानाति, सा तस्मिन् गायके विश्वासं करोति। अयम् इमां वादिकाम् आह्वयति, अयम् अनया वादिकया सह आलपति, अयम् अस्यै वादिकायै मिष्टान्नं ददाति, अयम् अस्याः वादिकायाः मिष्टान्नं प्राप्नोति, अयम् अस्याः वादिकायाः गृहं जानाति, अयम् अस्यां वादिकायां विश्वासं करोति। इयम् अनेन वादकेन सह आलपति, इयम् अस्मै वादकाय मिष्टान्नं ददाति, इयम् अस्य वादकस्य गृहं जानाति, इयम् अस्मिन् वादके विश्वासं करोति। अहं त्वं सः सा अयम् इयम् अस्मि असि अहं त्वं सः सा अयम् इयम् अस्ति सा मां त्वां तां ताम् इमम् इमम् वदति हरिः मां त्वां तां ताम् इमम् आहूयति मया त्वया तेन तया इनयाना किं कृतं मया त्वया तेन तया इनयाना एतु सः मह्यं तुभ्यं तस्मै
यं तस्मै तस्यै आययैने ददाति नमः मत्तस्मत्तस्य आत्या न गृह्णाति हरि मत्तस्मत्तस्य आत्या न एतु परं मम तव तस्य तस्य या न कुत्र गृहं मम तव तस्य या न स्थानमिदं मयि त्वयि तस्मिन् तस्याम् ईयामि ज्वलति अग्नि मयि त्वयि तस्मिन् तस्याम् ईयामि विश्वसिते मयि त्वयि तस्मिन् तस्याम् ईयामि विश्वसिते मयि त्वयि तस्मिन् तस्याम् ईयामि विश्वसिते अ प्लस आ प्लस आ प्लस आ प्लस आ उत्तर संख्यां वद संधि विच्छेदं च कुरु हिमालय नंबर 2 हिम प्लस आलय विद्याभ्यास नंबर 3 विद्या प्लस अभ्यास पुष्पांजलि नंबर 1 पुष्प प्लस अंजलि विद्यालय नंबर 4 विद्या प्लस आलय ई प्लस ई प्लस ई प्लस ई प्लस ई गिरीश नंबर 2 गिरी प्लस ईशा रवींद्र नंबर 1 रवि प्लस इंद्र सतीव नंबर 3 सती प्लस इव सतीश नंबर 4 सती प्लस ईशा उ प्लस उ प्लस उ प्लस उ प्लस उ सूक्ति नंबर 1 सु प्लस उक्ति बधूत्साह नंबर 3 बधु प्लस उत्साह साधुचुः नंबर 2 साधु प्लस ऊचु वधूर्मिका नंबर 4 वधु प्लस ऊर्मिका अ प्लस ई ए आ प्लस ई आ प्लस ई नरेंद्र नंबर 1 नर प्लस इंद्र महेंद्र नंबर 3 महा प्लस इंद्र गणेश नंबर 2 गण प्लस ईश महेश्वर नंबर 4 महा प्लस ईश्वर small together big together. This is the Paninian way. Sri Aurobindo also arranges this way. Padona नंबर 2 पाद प्लस ऊन सूर्योदय नंबर 1 सूर्य प्लस उदय महोर्मि नंबर 4 महा प्लस ऊर्मि महोत्सव नंबर 3 महा प्लस उत्सव सदैव नंबर 3 सदा प्लस एव एकैक नंबर 1 एक प्लस एक तवैश्वर्यम नंबर 2 तव प्लस ऐश्वर्य महैश्वर्यम नंबर 4 महा प्लस ऐश्वर्य वनौषधि नंबर 1 वन प्लस औषधि तवौषधम नंबर 2 तव प्लस औषधम महौषधि नंबर 3 महा प्लस औषधि महौत्सुक्यम नंबर 4 महा प्लस औत्सुक्यम इत्यादि नंबर 2 इति प्लस आदि यद्यपि नंबर 1 यदि प्लस अपि इत्युवाच नंबर 3 इति प्लस उवाच इत्येवम नंबर 4 इति
plus A1. Sadhu. Read the chart. Is it clear? Yes. She plus ana, Shayana, che plus ana, Chayana, ve plus ana, Vayana, nai plus aka. Nayaka. Write each answer with proper steps. This is your homework. Read the chart. Bho plus ana, Vavana, yo plus ana, Yavana, bho plus a plus ti, Bhavati, pau aka. Pavaka. Write each answer with proper steps. This is your homework. When I say kah, I am in column A. When I say aham, I am in row 1. The answer is koham. Similarly, when I say sah, I am in column A. When I say aham, I am in row 1. The answer is soham. We can sing this. Koham, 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 soham, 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 koham, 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 soham, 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 soham. When I say Rama, where am I? Column A. When I say Agachati, Row 2. the answer is Lopa. Lopa means Visarga is deleted. The answer is Rama Agachati. Similarly, Rama Ichchati. The answer is Rama Ichchati. Rama Upavishati. Rama Upavishati. When I say Rama, where am I? Column A. When I say Gachati, where am I? Row 3. The answer is Ramo Gachati. when I say Balaka, where am I? Column B. When I say Agachan, Row 1. the answer is Lopa. That means Balaka Agachan. When I say Balaka, where am I? Column D. When I say Agachanti, Row 2. the answer is Balaka Agachanti. when I say Balaka Column B. Gachanti, Row 3. the answer is Balaka Gachanti. Kabih Column C. Alikhat. Row 1. The answer is Kabira Likhat. Kabih Column C. Agachati. Row 2. The answer is Kabir Agachati. Kabih Column C. Gachati. Row 3. The answer is Kabir Gachati. Sadhu. No change, no change. That means Visarga remains. Kakah kayati, kakah kayati. Rama khadati, Rama khadati. Rama pathati, Rama pathati. Vriksha phalati, vriksha phalati. Punah cha, punascha. Shirah cheda, Shirashcheda. Dhanu tankara, dhanush tankara. Namah te, namaste. Is it clear? Yes. Sadhu. For the masculine and feminine words, there is 1.5 rule. A is the one rule. Make the half letter full is a half rule.
There is another rule for neuter words. Total 2.5 rules. Is it clear? Yes. साधु ते सर्वे बालकाः जानन्ति ते सर्वे बालकाः कर्तुं शक्नुवन्ति ते सर्वे मुनयः जानन्ति ते सर्वे मुनयः कर्तुं शक्नुवन्ति ते सर्वे साधवः जानन्ति ते सर्वे साधवः कर्तुं शक्नुवन्ति. कंटिन्यू. ताः सर्वाः बालिकाः जानन्ति ताः सर्वाः बालिकाः कर्तुं शक्नुवन्ति ताः सर्वाः युवतयः जानन्ति ताः सर्वाः युवतयः कर्तुं शक्नुवन्ति ताः सर्वाः गृहिण्यः जानन्ति ताः सर्वाः गृहिण्यः कर्तुं शक्नुवन्ति ताः सर्वाः कारवः जानन्ति ताः सर्वाः कारवः कर्तुं शक्नुवन्ति ताः सर्वाः वध्वः जानन्ति ताः सर्वाः वध्वः कर्तुं शक्नुवन्ति. साधु. हे बालकाः अत्र आगच्छत हे मुनयः अत्र आगच्छत हे साधवः अत्र आगच्छत. कंटिन्यू. हे बालिका अत्र आगच्छत हे युवतयः अत्र आगच्छत हे गृहिण्यः अत्र आगच्छत हे कारवः अत्र आगच्छत हे बध्वः अत्र आगच्छत. हरिः तान् सर्वान् बालकान् आह्वयति हरिः तान् सर्वान् बालकान् पृच्छति हरिः तान् सर्वान् मुनीन् आह्वयति हरिः तान् सर्वान् मुनीन् पृच्छति हरिः तान् सर्वान् साधून् आह्वयति हरिः तान् सर्वान् साधून् पृच्छति. कंटिन्यू. हरि ताः सर्वाः बालिकाः आह्वयति हरि ताः सर्वाः बालिकाः पृच्छति हरि ताः सर्वाः युवती आह्वयति हरि ताः सर्वाः युवती पृच्छति हरि ताः सर्वाः गृहिणी आह्वयति हरि ताः सर्वाः गृहिणी पृच्छति हरि ताः सर्वाः कारुः आह्वयति हरि ताः सर्वाः कारुः पृच्छति हरि ताः सर्वाः वधूः आह्वयति हरि ताः सर्वाः वधूः पृच्छति. साधु. हरिः तैः सर्वैः बालकैः सह आलपितुम् इच्छति हरिः तैः सर्वैः मुनिभिः सह आलपितुम् इच्छति हरिः तैः सर्वैः साधुभिः सह आलपितुम् इच्छति. कंटिन्यू. हरि ताभिः सर्वाभिः बालिकाभिः सह आलपितुम् इच्छति हरि ताभिः सर्वाभिः युवतिभिः सह आलपितुम् इच्छति हरि ताभिः सर्वाभिः गृहिणीभिः सह आलपितुम् इच्छति हरि ताभिः सर्वाभिः कारुभिः सह आलपितुम् इच्छति हरि ताभिः सर्वाभिः वधूभिः सह आलपितुम् इच्छति. साधु. हरिः तेभ्यः सर्वेभ्यः बालकेभ्यः मिष्टान्नं ददाति हरिः तेभ्यः सर्वेभ्यः मुनिभ्यः मिष्टान्नं ददाति हरिः तेभ्यः सर्वेभ्यः साधुभ्यः मिष्टान्नं ददाति हरिः तेभ्यः सर्वेभ्यः बालकेभ्यः मिष्टान्नं प्राप्नोति हरिः तेभ्यः सर्वेभ्यः मुनिभ्यः मिष्टान्नं प्राप्नोति हरिः तेभ्यः सर्वेभ्यः साधुभ्यः मिष्टान्नं प्राप्नोति. कंटिन्यू. हरि ताभ्यः सर्वाभ्यः बालिकाभ्यः मिष्टान्नं ददाति हरि ताभ्यः सर्वाभ्यः युवतिभ्यः मिष्टान्नं ददाति हरि ताभ्यः सर्वाभ्यः गृहिणीभ्यः मिष्टान्नं ददाति हरि ताभ्यः सर्वाभ्यः कारुभ्यः
मिष्टान्नं ददाति हरिः ताभ्यः सर्वाभ्यः वधूभ्यः मिष्टान्नं ददाति हरिः ताभ्यः सर्वाभ्यः बालिकाभ्यः मिष्टान्नं प्राप्नोति हरिः ताभ्यः सर्वाभ्यः युवतीभ्यः मिष्टान्नं प्राप्नोति हरिः ताभ्यः सर्वाभ्यः गृहिणीभ्यः मिष्टान्नं प्राप्नोति हरिः ताभ्यः सर्वाभ्यः कारुभ्यः मिष्टान्नं प्राप्नोति हरिः ताभ्यः सर्वाभ्यः वधूभ्यः मिष्टान्नं प्राप्नोति। साधु। हरिः तेषां सर्वेषां बालकानां गृहं जानाति हरिः तेषां सर्वेषां मुनीनां गृहं जानाति हरिः तेषां सर्वेषां साधूनां गृहं जानाति। कंटिन्यू। हरिः तासां सर्वासां बालिकानां गृहं जानाति हरिः तासां सर्वासां युवतीनां गृहं जानाति हरिः तासां सर्वासां गृहिणीनां गृहं जानाति हरिः तासां सर्वासां कारूणां गृहं जानाति हरिः तासां सर्वासां वधूनां गृहं जानाति। साधु। हरिः तेषु सर्वेषु बालकेषु विश्वासं करोति हरिः तेषु सर्वेषु मुनिषु विश्वासं करोति हरिः तेषु सर्वेषु साधुषु विश्वासं करोति। कंटिन्यू। हरिः तासु सर्वासु बालिकासु विश्वासं करोति हरिः तासु सर्वासु युवतीषु विश्वासं करोति हरिः तासु सर्वासु गृहिणीषु विश्वासं करोति हरिः तासु सर्वासु कारुषु विश्वासं करोति हरिः तासु सर्वासु वधूषु विश्वासं करोति। साधु। एकस्मिन् कार्यक्रमे बालकाः बालिकाः वृद्धाः शिशवः मित्राणि शत्रवः युवकाः युवतयः धनिकाः दरिद्राः आसन्। वयं तत्र बालकान् बालिकाः वृद्धान् शिशून् मित्राणि शत्रून् युवकान् युवतीः धनिकान् दरिद्रान् अपश्याम। तत्स्थानं बालकैः बालिकाभिः वृद्धैः शिशुभिः मित्रैः शत्रुभिः युवकैः युवतीभिः धनिकैः दरिद्रैः पूरितम् आसीत्। अस्माभिः बालकेभ्यः बालिकाभ्यः वृद्धेभ्यः शिशुभ्यः मित्रेभ्यः शत्रुभ्यः युवकेभ्यः युवतीभ्यः धनिकेभ्यः दरिद्रेभ्यः प्रवेशपत्रं दत्तम्। अस्माभिः बालकेभ्यः बालिकाभ्यः वृद्धेभ्यः शिशुभ्यः मित्रेभ्यः शत्रुभ्यः युवकेभ्यः युवतीभ्यः धनिकेभ्यः दरिद्रेभ्यः धनं गृहीतम्। बालकानां बालिकानां वृद्धानां शिशूनां मित्राणां शत्रूणां युवकानां युवतीनां धनिकानां दरिद्राणां संख्या 5,000 आसीत्। बालकेषु बालिकासु वृद्धेषु शिशुषु मित्रेषु शत्रुषु युवकेषु युवतीषु धनिकेषु दरिद्रेषु बहवः कार्यक्रमस्य प्रशंसाम् अकुर्वन्। हे बालकाः बालिकाः वृद्धाः शिशवः मित्राणि शत्रवः युवकाः युवतयः धनिकाः दरिद्राः यूयं पुनः अस्माकं कार्यक्रमं द्रष्टुम् आगच्छत। Write all this in your notebook. This is your homework. यूयम् अस्मान् आह्वयथ यूयम् अस्माभिः सह आलपथ यूयम् अस्मभ्यं मिष्टान्नं दत्थ
यूयम् अस्मत् मिष्टान्नं प्राप्नुथ, यूयम् अस्माकं गृहं जानीथ, यूयम् अस्मासु विश्वासं कुरुथ। वयं युष्मान् आह्वयामः, वयं युष्माभिः सह आलपामः, वयं युष्माभ्यं मिष्टान्नं दद्मः, वयं युष्मात् मिष्टान्नं प्राप्नुमः, वयं युष्माकं गृहं जानीमः, वयं युष्मासु विश्वासं कुर्मः। ते ताः सर्वाः गायिकाः आह्वयन्ति, ते ताभिः सर्वाभिः गायिकाभिः सह आलपन्ति, ते ताभ्य सर्वाभ्य गायिकाभ्य मिष्टान्नं ददति, ते ताभ्य सर्वाभ्य गायिकाभ्य मिष्टान्नं प्राप्नुवन्ति, ते तासां सर्वासां गायिकानां गृहं जानन्ति, ते तासु सर्वासु गायिकासु विश्वासं कुर्वन्ति। नाउ यू डू। ताः तान् सर्वान् गायकान् आह्वयन्ति, ताः तैः सर्वैः गायकैः सह आलपन्ति, ताः तेभ्यः सर्वेभ्यः गायकेभ्यः मिष्टान्नं ददति, ताः तेभ्यः सर्वेभ्यः गायकेभ्यः मिष्टान्नं प्राप्नुवन्ति, ताः तेषां सर्वेषां गायकानां गृहं जानन्ति, ताः तेषु सर्वेषु गायकेषु विश्वासं कुर्वन्ति। इमे इमाः सर्वाः वादिकाः आह्वयन्ति, इमे आभिः सर्वाभिः वादिकाभिः सह आलपन्ति, इमे आभ्य सर्वाभ्य वादिकाभ्य मिष्टान्नं ददति, इमे आभ्य सर्वाभ्य वादिकाभ्य मिष्टान्नं प्राप्नुवन्ति, इमे आसां सर्वासां वादिकानां गृहं जानन्ति, इमे आसु सर्वासु वादिकासु विश्वासं कुर्वन्ति। नाउ यू डू। इमान् सर्वान् वादकान् आह्वयन्ति, इमाः एभिः सर्वैः वादकैः सह आलपन्ति, इमाः एभ्यः सर्वेभ्यः वादकेभ्यः मिष्टान्नं ददति, इमाः एभ्यः सर्वेभ्यः वादकेभ्यः मिष्टान्नं प्राप्नुवन्ति, इमाः एषां सर्वेषां वादकानां गृहं जानन्ति, इमाः एषु सर्वेषु वादकेषु विश्वासं कुर्वन्ति। साधु। इयं वयं ते ता इमे इमा युष्मन् अस्मन्तान्त इमान् इमा इयं वयं ते ता इमे इमा युष्मन् अस्मन्तान्त इमान् इमा युष्माभिरस्माभिस्तैताभिरेभिराभि युष्माभ्यम् अस्माभ्यं तेभ्यस्ताभ्य तेभ्य आभ्य युष्माभिरस्माभिस्तैताभिरेभिराभि युष्माभ्यम् अस्माभ्यं तेभ्यस्ताभ्य एभ्य आभ्य इयं वयं ते ता इमे इमा युष्मन् अस्मन्तान्त इमान् इमा युष्मत् अस्मत् तेभ्यस्ताभ्य एभ्य आभ्य युष्माकम् अस्माकं तेषां तासां तेषाम् आसां युष्मत् अस्मत् तेभ्यस्ताभ्य एभ्य आभ्य युष्माकम् अस्माकं तेषां तासां तेषाम् आसां इयं वयं ते ता इमे इमा युष्मन् अस्मन्तान्त इमान् इमा
तेषु तासु एषु आसु ऐभि एभ्य नाम एषु आम चसु युष्मासु अस्मासु तेषु तासु एषु आसु ऐभि एभ्य नाम एषु आम चसु इयं वयं ते ता इमे इमा युष्मान् अस्मान् तान्ता इमान् इमा इयं वयं ते ता इमे इमा युष्मान् अस्मान् तान्ता इमान् इमा. Where to use sa and where to use sha. Sa is preceded by halant a or a and sha is preceded by other vowels. Examples asmasu, yushmasu. Is it clear? Yes. Add su or shu to the word I say. Samrat, Samratsu, Raja, Rajasu, Lata, Latasu, Yuvati, Yuvatishu, Muni, Munishu, Nadi, Nadishu, Sadhu, Sadhusu, Dhenu, Dhenusu, Badhu, Vadhushu, Deve, Deveshu, Go, Goshu, Nau, Naushu,